बिल्वाष्टहं त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रयायुधं त्रिजन्मपापसंहारम् एकबिल्वं शिवार्पणम्। शिखास्त्रिशाखैः बिल्वपत्रैश्च अर्चित्रैः कोमलैः शुभैः तव पूजां करिष्यामि एकबिल्वं शिवार्पणम्। कोटिकन्या महादानं तिलपर्वतकोटयः काञ्चनं शैलदानेन एकबिल्वं शिवार्पणम्। काशीक्षेत्रनिवासं च कालभैरवदर्शनं प्रयागे माधवं दृष्ट्वा एकबिल्वं शिवार्पणम्। इन्दुवारे वृतं स्थित्वा निराहारो महेश्वराः नक्तं कौष्यामि देवेश एकबिल्वं शिवार्पणम्। रामलिङ्गप्रतिष्ठा च वैगाहिककृतं तदा तडागानि च सन्धानम् एकबिल्वं शिवार्पणम्। अखण्डबिल्वपत्रं च आयुधं शिवभूषणं कृतं नाम सहस्रेण एकबिल्वं शिवार्पणम्। उमाया सगदिभ्यश्च नन्दीवाहनमेव च भस्मलेपन सर्वाङ्गम् एकबिल्वं शिवार्पणम्। शालग्रामेषु विप्राणां तडागं दशकूपयोः यज्ञनकोटिसहस्रस्य एकबिल्वं शिवार्पणम्। दन्तिकोटिसहस्रेषु अश्वमेध मेधकृतौ अश्वमेधसनानि च वाजपेय सदानि च कोटिकन्या महादानम् एकबिल्वं शिवार्पणम्। बिल्वानां दर्शनं पुण्यं स्पर्शनं पापनाशनम् अघोरपापसंहारम् एकबिल्वं शिवार्पणम्। सहस्रवेदपाठेषु ब्रह्मस्थापनमुच्यते अनेकवृतकोटीनाम् एकबिल्वं शिवार्पणम्। अन्नदानसहस्रेषु सहस्रोपनयनं तदा अनेकजन्मपापानि एकबिल्वं शिवार्पणम्। बिल्वाष्टकमिदं पुण्यं यः पठे शिवसन्निधौ शिवलोकमवाप्नोति एकबिल्वं शिवार्पणम्। ॐ विकल्प बिल्वाष्टकं सम्पूर्णम्।